मधुसूदन ओजावर्यैः प्रणीतं दर्शनम् अद्वैत दर्शनात् आचार्य शंकर भगवत्पाद संप्रदाये विद्यमानात् अद्वैत दर्शनात् विलक्षणं भिन्नमेव मया अनुभूयते। तर्हि कुत्र कुत्र भेदाः वर्तन्ते, अद्वैत संप्रदायापेक्षया वैलक्षण्यानि कानि, सालक्षण्यानि कानि इत्येतत् सर्वं यदि स्पष्टम् अवगन्तव्यं तर्हि तत्र एतावन्मात्रेण तद् अवगन्तुं न शक्यते इति वयं जानीमः। वस्तुतस्तु अस्य सिद्धान्तस्य अयमेव अभिप्रायः इति सम्यक् अवगन्तव्यं चेत् परमतं पूर्वपक्षीकृत्य तत् खण्डनपूर्वकं यदा स्वमतं समर्थ्यते यस्मिन् ग्रन्थे तादृशान् ग्रन्थान् पठित्वा मतस्थितिं सम्यक् वयम् अवगन्तुं शक्नुमः। परन्तु तथाविधः अयं ग्रन्थः यः मया उपलब्धः सः तथा न दृश्यते। तत्र केचन प्रमेयविशेषाः प्रायेण प्रतिज्ञामात्रेण निरूपिताः, विशिष्य प्रमाणविचारो वा परीक्षा वा तत्र नास्ति। एवञ्च परीक्षाग्रन्थाः यावता नोपलभ्यन्ते तावता तन् निरूपयितुं वयं न शक्ष्यामः। तथापि यावदुपलब्धं मया तावन्मात्रेण किञ्चित् निरूप्यते। कांश्चन अंशान् दृष्ट्वा एतैः महाभागैः प्रणीतान् कांश्चन ग्रन्थभागान् दृष्ट्वा शाङ्करं मतम् अद्वैतदर्शनं यदस्ति तेन सह साम्यं क्वचित् प्रतीयते। यथा ब्रह्मतत्त्वं निर्विशेषम् अङ्गीकर्तव्यम् इति इदम् एतैरपि उच्यते। निर्विशेषं ब्रह्मतत्त्वम् एतेषां मते स्वीक्रियते इति अवगच्छामः। परन्तु एतत् कथनमात्रेण न सिद्ध्यति यावता जगतो मिथ्यात्वं न अङ्गीक्रियते, जगतः प्रपञ्चस्य कारणत्वमपि ब्रह्मणि आरोपितमिति नाङ्गीक्रियते, तावन्मात्रेण निर्विशेषं ब्रह्म तत्त्वम् इत्येतत् प्रतिज्ञामात्रं भविष्यति। तस्य स्वरूपं यथा अद्वैतवेदान्ते स्वीकृतं तथैव अत्रापि स्वीकृतम् इति वयं वक्तुं न शक्नुमः। किन्तु तत् किञ्चित् पारिभाषिकमेव निर्विशेषत्वम् एतैः अङ्गीकृतमित्येव वक्तव्यं भवति। अद्वैतसम्प्रदाये तु निर्विशेषत्वम् इत्युक्ते निर्विशेषत्वमिति यथाश्रुत एव तस्य अर्थः। विशेषसा न कश्चित् विशेषः तत्र अङ्गीक्रियते। समसत्ताकः ब्रह्मणः यादृशं सत्यत्वं तादृशं सत्यत्वं कस्यापि नास्ति इति कृत्वा निरङ्कुशमेव तस्य अपरिच्छिन्नत्वम् अङ्गीकृतं वर्तते। तस्मात् इदं यादृशं निर्विशेषत्वं शुद्धस्य ब्रह्मणः परमार्थतत्त्वस्य अद्वैतवेदान्ते स्वीकृतं तथा एतैः स्वीकृतम् इति वक्तुं न शक्यते इति एकः अंशः। परन्तु निर्विशेषं ब्रह्म इति किञ्चित् स्वीकृतं दृश्यते। तत्र च यानि प्रमाणानि अद्वैतशास्त्रे प्रदर्श्यन्ते उपनिषद्वाक्यानि तान्येव एतैरपि प्रमाणत्वेन प्रदर्श्यमानानि भवन्ति। तत्र उक्तं संविदन्ति न यं वेदाः विष्णुर्वेद नवा विधिः इत्येकं वाक्यं प्रदर्शितम्। वेदाः यं न संविदन्ति, यं परमात्मानं न प्रकाशयन्ति, विष्णुर्वा शिवो वा ब्रह्मा वा यत् स्वरूपं न जानाति, यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति तैत्तिरीयवाक्यं। यस्यामतं तस्य मतं मतं यस्य न वेदसः अविज्ञातं विजानतां विज्ञातम् अविजानताम् इत्यादि केनोपनिषद्वाक्यम्। एतानि सर्वाणि वाक्यानि अत्र उदाहृतानि दृश्यन्ते। एतैर्वाक्यैः ब्रह्मतत्त्वं निर्विशेषम् अतः तत् ज्ञातुमेव न शक्यते इत्येवम् अर्थः प्रतीयते। यदा एवं ज्ञातुमेव अशक्यं किञ्चित् तत्त्वं शास्त्रेण बोध्यते इत्युच्यते तर्हि
झटित्येव कश्चन प्रश्नः तत्र समायाति। अवाङ्मनसगोचरं यदा तत्त्वं किमपि शास्त्रेण स्वीक्रियते तर्हि तत् अवाङ्मनसगोचरत्वादेव अवगन्तुम् अशक्यत्वादेव अवबोधनाय प्रवृत्तं शास्त्रमपि व्यर्थमित्येव भविष्यति। तस्मात् शास्त्रस्य वैयर्थ्यं तत्र किमपि लक्षणं नास्ति इत्यादिकम् आयाति। एवं सति शास्त्रं व्यर्थम् इति एकः शङ्का समायाति। तस्याः शङ्कायाः समाधानम् अद्वैतग्रन्थे प्रकारान्तरेण क्रियते, एतैः प्रकारान्तरेण क्रियते। एते वदन्ति ब्रह्मणः स्वरूपं केनापि वाक्येन लक्षयितुं न शक्यते, ब्रह्मणि स्वरूपलक्षणमेव नास्ति इत्यभिप्रायेण ब्रह्मस्वरूपम् अवगन्तुं न शक्यते इत्युच्यते। तर्हि शास्त्रं व्यर्थं स्यात् किल इत्युक्ते शास्त्रं व्यर्थं न भवति, तटस्थलक्षणानि सन्ति इति। तटस्थलक्षणानि शास्त्रेण उपस्थाप्यन्ते, न तु स्वरूपलक्षणानि। एवञ्च स्वरूपलक्षणं ब्रह्मणि निर्विशेषे ब्रह्मणि नास्ति इति कृत्वा ब्रह्म वाचाम् अगोचरम् इत्येवं श्रुतयः वदन्ति इति एतेषाम् आशयः। प्रसिद्धे तु अद्वैतसिद्धान्ते एवं नोच्यते। तत्र तु स्वरूपलक्षणं सत्यं ज्ञानम् अनन्तं ब्रह्म, विज्ञानमानन्दं ब्रह्म इत्यादीनि लक्षणानि ब्रह्मस्वरूपपराणि, निर्विशेषं ब्रह्मस्वरूपम् उपस्थापयन्ति, लक्षणया बोधयन्ति इत्येतत् स्वीकृतमेव। जगत्कारणत्वादिकं यैर्वाक्यैरुच्यते तानि वाक्यानि तटस्थलक्षणपराणि भवन्ति इत्येवं निर्विशेषे अपि ब्रह्मतत्त्वे स्वरूपलक्षणमपि भवति, तटस्थलक्षणमपि भवति इत्येव अद्वैतिनाम् आशयः। एवं तर्हि अवगन्तुं न शक्यते इत्यस्य अर्थः कः इति तु प्रकारान्तरेण तत्र समाधानं वदन्ति। अवगन्तुं न शक्यते इत्यर्थः यथा श्रुतिवाक्यानि अथवा यथा प्रमाणानि प्रमेयान्तरम् अवगमयन्ति तथा ब्रह्मस्वरूपं न अवगमयन्ति इत्याशयः। किं तत्र वैलक्षण्यम् इत्युक्ते तत्र घटादीनां बाह्यानां पदार्थानां प्रकाशनम् इन्द्रियादिभिः प्रमाणैः क्रियते इत्यस्य अर्थः कः इत्युक्ते प्रमाणद्वारा अविद्यायां निवृत्तायां तदवच्छिन्नं चैतन्यं तत्र प्रकाशते, प्रकाशमानेन तेन चैतन्येन अभिव्याप्यं घटादिकमपि प्रकाशते इत्येवं प्रकाश्यमानत्वं घटादीनां चैतन्येन अवभास्यत्वं घटादीनां जडानां वर्तते इति जडानां स्थितिः। ब्रह्मचैतन्यं स्वयमेव चैतन्यरूपम् इति कृत्वा चैतन्येन प्रकाश्यत्वरूपं प्रकाश्यत्वं तत्र वक्तव्यं नास्ति, किन्तु केवलं वृत्तिव्याप्यत्वमात्रं वक्तव्यम् इत्यभिप्रायेण वेदान्तवाक्यैः ब्रह्म न बोध्यते इत्युक्ते वेदान्तवाक्यजन्यवृत्त्या निवृत्ताविद्यं चैतन्यं ब्रह्मस्वरूपं प्रकाशयति इति तु नास्ति, किन्तु तत्र अज्ञाननिवृत्तिमात्रं वेदान्तवाक्यैः कर्तव्यं। तत्तु वेदान्तवाक्यानि कुर्वन्ति एव, तस्मात् वेदान्तवाक्यानि व्यर्थानि न भवन्ति इत्येवं प्रकारान्तरेण समाधानं यच्छन्ति अद्वैतवेदान्तिनः। एवमेव क्वचित् शक्त्या न प्रकाशयन्ति तथापि लक्षणया प्रकाशयन्ति इत्येवं एतादृशानां वाक्यानां गतिं कल्पयन्ति इति इदम् एकं वैलक्षण्यम् अत्र दृश्यते। अचिन्त्याः खलु ये भावा नतां तर्केण गोचयेत् प्रकृतिभ्यः परं यच्च तदचिन्त्यस्य लक्षणम् इत्येतत् महाभारतवाक्यं भगवत्पादाचार्यैः अत्र आरम्भणाधिकरणे उद्धृतम्। आरम्भणाधिकरणे न, तत्र विलक्षणत्वाधिकरणे उद्धृतम्। एतैरपि इदं वाक्यम् उदाहृतमेव, परन्तु तत्र किमर्थम् इत्युक्ते निर्विशेषं परं ब्रह्म शास्त्रेण बोधयितुं स्वरूपलक्षणद्वारा बोधयितुं न शक्यते इत्येतदर्थम् इदम् उदाहृतं दृश्यते। एवञ्च शास्त्रस्य वैयर्थ्यम् एवं परिहर्तव्यम् इति एतेषां महाशयानाम् अभिप्रायो वर्तते इति अवगम्यते। इदानीम् इतः परम् अनेकथा विभागः तत्र प्रदर्शितः। इदमेव ब्रह्म जगत्कारणम् इत्यपि निरूप्यते, यद्यपि निर्विशेषं तत् तथापि तस्य जगत्कारणत्वम् एते निरूपयन्ति इति विशेषः। इदम् अद्वैतसिद्धान्तेपि निरूप्यते, नास्ति न निरूप्यते इति न।
परन्तु निर्विशेषस्य मायासम्बन्धेन जगत्कारणत्वं निरूप्यते। एतेपि मायासम्बन्धेन जगत्कारणत्वं निरूपयन्ति, परन्तु मायासम्बन्धेन निरूप्यमाणं जगत्कारणत्वम् अवास्तवमिति न वदन्ति। अद्वैतसिद्धान्ते तु यतः मायासम्बन्धेनैव निर्विशेषस्य जगत्कारणत्वम्, अत एव तद् अवास्तवं मिथ्या इत्येवं स्वीक्रियते इति ततः अस्य सम्प्रदायस्य वैलक्षण्यम् अवगम्यते। एवञ्च एतेषां सम्प्रदायानुसारं सत्यमेव जगत्कारणत्वं, परन्तु तत् मायासम्बन्धयोगेन भवति, तदपि औपाधिके परिच्छिन्नप्रदेशे ब्रह्मणं प्राप्नोति ब्रह्मतत्त्वम् इति। ब्रह्मणं प्राप्नोति इति कृत्वा एव ब्रह्मा ब्रह्मा इति उच्यते। एवञ्च दृढिवृद्धौ इति धातोः रूपमिदम् इति कृत्वा मनिं प्रत्यये रूपमिदम् इति कृत्वा ब्रह्मणात्मकत्वं ब्रह्मणः अवगम्यते, परन्तु इदं ब्रह्मणात्मकत्वं ब्रह्मणो न स्वभावः इत्यपि एते निरूपयन्ति। ब्रह्मणात्मकत्वादेव ब्रह्मा इति वक्तव्यं, परन्तु ब्रह्मणः ब्रह्मणात्मकत्वमपि न स्वकीयं, किन्तु मायोपाधिकृतम् इति। इयं च माया ब्रह्मणि सर्वात्मना व्याप्य तिष्ठति इति नास्ति, किन्तु ब्रह्मणि ब्रह्मस्वरूपे एकदेशः माया परिच्छेदरहितोऽपि वर्तते इति निरूपयन्ति। एवञ्च यत्प्रदेशावच्छेदेन ब्रह्मस्वरूपं मायया आच्छन्नम् अथवा माया विशिष्टं वर्तते, तस्मिन् प्रदेशे ब्रह्मणि जगद्विक्षेपो वर्तते। कार्त्स्न्येन ब्रह्मा ब्रह्मणं न प्राप्नोति। यावति प्रदेशे ब्रह्मणि माया वर्तते, तावति प्रदेशे विश्वसृष्टिर्जायते। एवञ्च यस्मिन् प्रदेशे माया न व्याप्नोति, तस्मिन् प्रदेशे विश्वसृष्टिर्नास्ति। माया च यं प्रदेशं परित्यजति, तस्मिन् प्रदेशे ब्रह्मचैतन्यं मुक्तं भवति इत्येवम् एतादृशीं बन्धमोक्षव्यवस्थां च कल्पयन्ति। अस्मिन् विश्वे परिवर्तमानस्वभावे अपि यत्किञ्चित् अपरिवर्तमानस्वभावम् अत्र वस्तु आभाति, तदेव ब्रह्मस्वरूपम् इत्येवं तां प्रत्यभिज्ञामादाय प्रपञ्चस्य ब्रह्म माया उभयात्मकत्वम् एते निरूपयन्ति। प्रपञ्चो नाम न केवलम् एकात्मकः, किन्तु ब्रह्म माया उभयात्मकः। तथा हि मायैव प्रपञ्चं विक्षिपति इत्येतद् यथा वेदान्त अद्वैतशास्त्रे स्वीकृतं, तथा एतैरपि आद्रियते। तस्मात् माया प्रपञ्चे कार्यपदार्थेषु व्याप्नोति। एवं न केवलं माया, ब्रह्मापि तत्र कारणं भवति। तस्मात् ब्रह्मणः कारणत्वं निरूपणीयम्, उपादानकारणत्वमेव निरूपणीयं। तस्मात् ब्रह्मणोऽपि स्वरूपं सद्रूपेण चिद्रूपेण च प्रपञ्चे अनुगतं वर्तते। अतः यत् स्वरूपम् अपरिवर्तमानं प्रपञ्चे दृश्यते, तदेव ब्रह्मस्वरूपम् अवगच्छ इत्येवं ब्रह्मस्वरूपस्य प्रत्यभिज्ञा प्रपञ्चादपि प्राप्तुं शक्यते इति एवं निरूपयन्ति। एतत् सदृशं निरूपणम् अद्वैतसम्प्रदायेपि दृश्यते, परन्तु रीतिः किञ्चित् विलक्षणा भवति। तत्र इदानीम् अहं न प्रविशामि, केवलं किञ्चित् वैलक्षण्यमस्ति इति सूचयितुमेव इच्छामि। एवञ्च त्रिविधपरिच्छेदशून्यत्वं ब्रह्मणो वर्तते इत्यपि स्वीकुर्वन्ति। तदपि तस्यापि निरूपणप्रकारः ईषद् विलक्षणो द्रष्टव्यः। एतस्यैव ब्रह्मणः विश्वातीतस्वरूपत्वम् अङ्गीकृतम् इति कृत्वा विश्वव्यतिरिक्तोऽपि कश्चित् भागः ब्रह्मणः अस्ति, विश्व अन्तर्गतोऽपि कश्चित् भागः ब्रह्मणः वर्तते इत्येवं निरूपयन्ति। विश्वस्वरूपान्तर्गतेन भागेन सृष्टं रूपं ब्रह्म अभिव्याप्नोति इति। विश्वव्यतिरिक्तः कश्चित् भागः यः वर्तते, तेन भागेन विश्वान्तर्गतं भागं ब्रह्म व्याप्नोति इत्येवं किञ्चित् विलक्षणा प्रक्रिया एतैः प्रदर्शिता वर्तते। पुनः निरूपयामि। ब्रह्मणि विश्वाकारेण परिणतः परिणतमिति नोच्यते, परन्तु विश्वकारणत्वविशिष्टः कश्चन भागः, विश्वकारणत्वरहितः कश्चन भागः इत्येवं ब्रह्मणि भागद्वयम् उपाधिना कल्पनीयम्। उपाधिश्च माया इत्येवं प्रकल्प्य किं कर्तव्यं? ब्रह्मणि विश्वकारणत्व अविशिष्टो यो भागो वर्तते, तदेव
ब्रह्मस्वरूपम् इति स्वीकर्तव्यम्। अयं च भागः किं करोति इत्युक्ते विश्वकारणत्वविशिष्टे ब्रह्मभागे व्याप्नोति इति स्वीक्रियते। एतदभिप्रायेणैव तत्सृष्ट्वा तदेवानुप्राविशत् इति श्रुतिर्व्याख्येया इत्यपि वदन्ति। यतोहि तत्सृष्ट्वा तदेव अनुप्राविशत् इति स्रष्टुरेव सृष्टिपदार्थे सृष्टेषु पदार्थेषु अनुप्रवेशः श्रूयते। अयम् अनुप्रवेशः कथं निरूपणीयः इत्यत्र बहु व्याख्यातं भगवत्पाद शङ्कराचार्यैः। तत्र तद्व्याख्यानं किमर्थं न स्वीकर्तव्यम् इत्यत्र कारणम् एते न प्रदर्शितवन्तः, अन्यत्र कदाचित् प्रदर्शितं स्यात्। मया दृष्टे ग्रन्थभागे तस्य विमर्शनं तु नास्ति। एते तु किञ्चित् प्रकारान्तरं प्रदर्शयन्ति। किं कुर्वन्ति इत्युक्ते ब्रह्मण एव प्रपञ्चाकारेण विकृतः कश्चित् भागः, अविकृतश्च कश्चित् भागः। अविकृतं भागमादाय ब्रह्म विकृते भागे अनुप्रविशति इत्येवं स्वीकर्तव्यम् इति। तत्र उदाहरणं च प्रादात् सूर्यकिरणोत्पन्न प्रतिबिम्बोपरि सूर्यकिरणज्योतिप्रसारवत् इति। सूर्यकिरणानि वर्तन्ते, सूर्यकिरणानां कुत्रचित् दर्पणादिषु प्रतिबिम्बो यदा भवति, अयं च प्रतिबिम्बः प्रतिबिम्बत्वविशिष्टं सूर्यकिरणमित्येव वक्तव्यं। तस्मिन् प्रतिबिम्बे सूर्यस्वरूपं सूर्यकिरणं यस्य सूर्यकिरणस्य अयं प्रतिबिम्बो भवति इत्युक्ते बिम्बभूतं सूर्यकिरणं तत्र अनुप्रविशति इति वदिदम् अनुप्रवेशनं द्रष्टव्यम् इत्येवं तत् सृष्ट्वा तदेव अनुप्राविशत् इति वाक्यस्य व्याख्यानं कुर्वन्ति। एवं स्थितं इत्युक्ते विश्वरूपेण स्थितम् इदं ब्रह्मतत्त्वं ब्रह्मस्वरूपम् इदानीं किञ्चित् तस्य नामकरणं क्रियते। पुनः पूर्वोक्तम् अनुस्मृत्य अग्रे गच्छामः। ब्रह्मणः स्वरूपम् इदानीं मायारूप उपाधिना द्वेधा परिकल्पितम्। एकः भागः तत्र विश्वकारणत्वरूपविशेषणशून्यः, एकः भागस्तु विश्वकारणत्वरूपविशेषणयुक्तः। तत्र विश्वकारणत्वरूपविशेषणयुक्तः यः भागः सः भागः प्रजापतिः इति शब्देन उच्यते इति। अग्रे किञ्चित् गतम्। प्रजापतिः इति तस्य नामकरणं कृतम्। इतः परं बहूनि नामानि तत्र अग्रे अग्रे विभज्य क्रियन्ते। किञ्चित् पठित्वा अहं मम व्याख्यानम् उपसंहरामि। अयं च प्रजापतिः जगत्कारणत्वविशिष्टं ब्रह्मैव इदानीं प्रजापतिः इति जातं। स च प्रजापतिः द्वेधा, अनिरुक्तः सर्वश्च इति। अनिरुक्तः इत्युक्ते कारणरूपः, कारणत्वविशिष्टं यत् स्वरूपं तद् अनिरुक्तम् इति शब्देन उच्यते। निरुक्तम् इति शब्देन अथवा सर्वः इति शब्देन कार्यरूपम् इदमित्थमित्येवं निर्देष्टुं शक्यं प्रपञ्चरूपं यद्वर्तते तदपि प्रजापतेरेव रूपम् इति कृत्वा सोऽपि प्रजापतिः इत्युच्यते। एवञ्च किं जातं, सर्वं मिलित्वा तत्र पञ्चविधानि रूपाणि परमेश्वरस्य जातानि इति वदन्ति। अमृतं, सत्यं, यज्ञः, विराट्, विश्वः इत्येव। कारणं ब्रह्म द्वेधा, अचिन्त्यं विज्ञेयं च इति कश्चन विभागः प्रदर्शितः। अचिन्त्यम् इत्युक्ते शुद्धं स्वरूपं, विज्ञेयम् इत्युक्ते अनेकैः षड्भिरंशैः उपेतम् इत्येवं व्याख्यानं कृतम्। तत्र षड्भिरंशैः इत्युक्ते षडंशाः प्रदर्शिताः। माया, कालः, माया, कला, गुणः इति एकं त्रिकं, विकारः, आवरणम्, अञ्जनम् इत्यन्यत् त्रिकं। तत्र माया, कला, गुणः इत्येतत् त्रिकं ब्रह्मणो महिमानः इति शब्देन उच्यते। अन्यत् त्रिकं पाप्मानः इत्येवम् उच्यते। कथमेवं वैलक्षण्यं जातम् इत्युक्ते माया, कला, गुणः इत्येभिः त्रिभिः गुणैः ब्रह्मस्वरूपस्य कापि हानिर्न जायते इत्येवं ब्रह्मस्वरूपेण यद्यपि एते विशेषाः सम्बद्धाः तथापि ब्रह्मस्वरूपम् इमे विशेषाः न अन्यथयन्ति इति कृत्वा एतेषां महिमानः इति संज्ञया आह्वानं कर्तव्यम्। अन्ये च विकारः, आवरणम्, अञ्जनम् इत्येतैः शब्दैः निर्दिश्यमानाः ये विशेषाः तेऽपि ब्रह्मस्वरूपेण सम्बद्धाः, परन्तु ते पाप्मानः इति उच्यन्ते। किमर्थम् इत्युक्ते ब्रह्मस्वरूपम् अन्यथयन्ति इति कृत्वा। ननु आत्मनस्वरूपं न अन्यथयन्ति केचन गुणाः इत्युक्तं ते अन्यथयन्ति न अन्यथयन्ति इत्युक्ते किं तद् आत्मस्वरूपम्, आत्मनः स्वाभाविकं स्वरूपं किं तद् इत्येवम् आशङ्कायां तत्र पञ्चविधं चतुर्विधं स्वरूपं निर्दिष्टम्।
आत्मनः स्वाभाविकं ब्रह्मणः स्वरूपं भूमा आनन्दः चैतन्यं सत्ता इत्येवम् एते चत्वारि स्वरूपाणि ब्रह्मणः स्वाभाविकानि स्वरूपाणि इत्युक्तम्। अनन्तरं पाप्मनां विभागः कृतः। पर्यायः ऊर्मिः आशयः अवस्था क्लेशः कर्मः विपक्तिः क्षेत्रम् इत्येवम् एते पाप्मविशेषाः ब्रह्मस्वरूपम् अन्यथयन्ति इत्येवं व्याख्यानं कृतम्। एवञ्च अन्ततो गत्वा इदानीम् अहम् उपसंहरामि निमेषत्रयेण। अत्र निर्विशेषम् एकं ब्रह्मतत्त्वम्, अनन्तरम् ईश्वरः, अनन्तरं केवल आत्मा इत्येवं त्रेधा कश्चन विभागः दृश्यते। निर्विशेषं ब्रह्मतत्त्वम् इति किम् उच्यते इति उक्तमेव। ईश्वरः इति शब्देन कः उच्यते इत्युक्ते विश्वशरीरः कश्चन चैतन्यविशेषः कल्पितः, सः ईश्वरः इति शब्देन उच्यते। विश्वशरीरः एवं वर्तते। अनन्तरं तत्र विश्वशरीरः इत्यत्र इतोपि तृतीयः पदार्थः पुरुषः इति। प्रच्युत ऐश्वर्यशरीरः विश्वेश्वरपुरुषः। पुनः स्पष्टीकरोमि, ब्रह्मशब्देन त्रिविधाः पदार्थाः उच्यन्ते इत्यादौ प्रतिज्ञा कर्तव्या। एकं तु निर्विशेषं ब्रह्म, अनन्तरम् ईश्वरः, अनन्तरं विश्वेश्वरपुरुषः इति। एकः निर्गुणः निर्विशेषः परमात्मा, अनन्तरम् ईश्वरः, अनन्तरं विश्वेश्वरपुरुषः इत्येवं त्रेधा वर्तते। तत्र निर्विशेषस्तु उक्तः, ईश्वरस्तु विश्वशरीरः इत्येवं व्याख्यातः, अन्यस्तु प्रच्युत ऐश्वर्यशरीरः विश्वेश्वरपुरुषः इत्येवं त्रेधा वर्तते। तस्यापि पुनः अव्ययः अक्षरः क्षरः इत्येवं कश्चन विभागः क्रियते। अनन्तरं प्रजापतिः इति यः निर्दिष्टः जगत्कारणत्वविशिष्टः ब्रह्मभागः, तस्यैव सः चतुर्थः अंशः। अंशत्रयम् इदानीम् ईश्वरस्य उक्तम्, इतः परं नाम ब्रह्मणः स्वरूपम् उक्तम्। अनन्तरं तु चतुर्थः कश्चन भागः प्रजापतिः, यज्ञः पञ्चमः भागः, विराट् विश्वः इत्येवं संज्ञया अनेके उच्यमानाः वर्तन्ते। एतेषाम् इदानीं स्वरूपम् एतैरेव विवृतं वर्तते। तत्र प्रजापतिशब्देन विश्वरूपेण स्थितः यः स एव प्रजापतिशब्देन उच्यते। ईश्वरशब्देनापि स एव खलु उच्यते इत्युक्ते तथा न। ईश्वरशब्देन विश्वशरीरः उच्यते, विश्वं शरीरं यस्थितः। प्रजापतिस्तु विश्वरूपेण एव स्थितः इति कश्चन विशेषः तत्र उक्तः। अनन्तरं यज्ञः इत्येकः पारिभाषिकशब्दः। यज्ञः इति त्रेधा वर्तते। आवपनम् अन्नादः अन्नम् इति एवं शब्दत्रयं निर्दिष्टम्। एतत् केवलं पठितुम् एव मया शक्यते, तस्य विवरणं तत्र ग्रन्थे नास्ति। यज्ञशब्देन उच्यमाने एव अयं विष्णुः रुद्रः ब्रह्मा इत्येवं त्रिभिः शब्दैः लोके पुराणेषु आख्यायते इति च वर्णनं दृश्यते। अनन्तरं विराट् इति एकं षष्ठं स्वरूपं निर्दिष्टं। तत्र प्रजालक्षण नानापरिग्रह धर्मग्रामवृत्तः विश्वरूपः उद्धृत सर्वशक्तिः इत्येवं तस्य विवरणं दृश्यते। इदं वाक्यं केवलम् एवमेव पठितुं मया शक्यते, तत्र किम् अभिप्रेतम् एतैः इति न स्पष्टं विद्मः। अनन्तरं विश्वः इति वर्तते। तस्य आवृतस्वरूपः अञ्जनधर्मैः सर्वैः संसृष्टः इति वर्तते। एतत् सर्वम् इदानीं जीवस्य स्वरूपम् इति न मन्तव्यम्। ईश्वरस्यैव केचन परमात्मन एव अनेके रूपभेदाः उच्यन्ते इति भाति। एतावता प्रमेयम् अस्य शास्त्रस्य प्रमेयं संक्षेपेण निरूप्य प्रमाणानां विचारेपि किञ्चित् अत्र आलोकः दत्तः। प्रमाणानि कानि भवन्ति इत्युक्ते वेदाः, उपनिषदः, दर्शनानि, मीमांसासूत्राणि, गीता इत्येवं पञ्चधा विभागः कृतः। तत्र वेदे किं प्रतिपाद्यते? वेदशब्देन उपनिषदः न गृह्यन्ते, कर्मकाण्डात्मको वेदः गृह्यते। तत्र अपरविद्या इति सा उच्यते। तत्र प्रजापतिः तत्र प्रमेयं भवति। प्रजापतिः इत्युक्ते तत्र किं भवति? विश्वरूपेण स्थितः परमात्मा इति स एव तत्र प्रतिपाद्यते। प्रसङ्गात् तु निर्विशेषं ब्रह्मतत्त्वं कदाचित् सूच्यते। अनन्तरम् उपनिषदः वर्तन्ते। उपनिषदः पराविद्या इति शब्देन उच्यन्ते। तत्र निर्विशेषं ब्रह्मतत्त्वम् उच्यते। प्रसङ्गात् कदाचित् सविशेषं स्वरूपम् उच्यते, प्रजापतिरपि उच्यते। अनन्तरं दर्शनानि वर्तन्ते। सर्वेषां दर्शनानां सूक्ष्मं तात्पर्यं तु एतादृशे ब्रह्मतत्त्वे एव। परन्तु स्थूलं तात्पर्यं पश्यामश्चेत् सृष्टः यः बाह्यप्रपञ्चः स एव
दर्शनानां विषयः इत्युक्तमस्ति। अनन्तरं मीमांसासूत्राणि किमर्थम् आगतानि इत्युक्ते मीमांसा नाम पूर्वमीमांसा उत्तरमीमांसा इति द्वयं। तत्र उभयत्रापि एतेषां परस्परविरोधपरिहाराय यत्नः क्रियते। गीताशास्त्रं किमर्थम् आगतम् इत्युक्ते एतेषु सर्वेष्वपि यत् न प्रतिपाद्यते अवशिष्टं यत्किञ्चित् निरूपणीयं लोकसम्बन्धि शास्त्रसम्बन्धि च तत्सर्वं निरूपयितुं गीताशास्त्रम् आगतम् इत्येवम् अहं मम वाचम् उपसंहर्तुम् इच्छामि। एतावता मया अस्य दर्शनस्य स्वरूपं विवृतम् इति मया न वक्तुं शक्यते। मम हस्ते लब्धानि कानिचित् ग्रन्थपुटानि आदाय यावत् किञ्चित् उक्तं। वस्तुगत्या एतस्मिन् ग्रन्थे विद्यमाना भाषा अपि अन्यत्र ग्रन्थेषु विद्यमाना या परिष्कृता शास्त्रभाषा सा न दृश्यते, किन्तु सामान्य अन्यादृशी काचन भाषा दृश्यते। तां भाषां दृष्ट्वा पारिभाषिकशब्दमयी सा भाषा दृश्यते। तत्र कस्यापि सिद्धान्तस्य स्वरूपं स्पष्टं न विज्ञातुं मया न पार्यते इत्येव भाति। तस्मात् यावत् किञ्चित् स्वरूपं परिभाषया अवगतं तावदेव इदानीं व्याख्यातुं शक्यम्। एतत् सर्वं किमर्थम् एवं रूपेण अद्वैतसिद्धान्तात् प्रच्युतिं स्वीकृत्य एवं व्याख्यानं कर्तव्यं। प्रसिद्धे अद्वैतग्रन्थे या निरूपणमर्यादा निर्गुणब्रह्मतत्त्वस्य उपपादनमर्यादा या वर्तते सा किमर्थमेतैः आचार्यैः उपेक्षिता इत्यपि वयं न विद्मः। एतत् सर्वं विद्वद्भिः पर्यालोचनीयं। तत्र ये परिश्रमं कृतवन्तः तैरेव वक्तव्यम् इति मया एतावत् पर्यन्तं सविनयम् उक्त्वा अहं वाचम् उपसंहरामि। अमुम् अवकाशं दत्तवतः सर्वान् नमस्कृत्य वाचम् उपसंहरामि। धन्यवादः।